अस्तु, सर्वेभ्यः नमस्काराः। भवान् अन्म्यूट् अपि कर्तुं शक्नोति, कोऽपि यदि वक्तुम् इच्छति चेत्। अद्य तु कक्षा नास्ति, अद्य परीक्षा नास्ति, अद्य उत्सवं नास्ति, अद्य किम् अस्ति इति इदानीम् अहं चिन्तयामि। किमपि नास्ति। अद्य यद् भवन्तः इच्छन्ति तदेव अद्य वक्तुं तदेव अत्र भवतु इति मम विचारः अस्ति। अतः इदानीं वर्षादिकं भवन्तः सर्वे सस्यं वा लता वा वर्गे पठित्वा परीक्षामपि लिखित्वा इत्यादि एकस्तरं समापितवन्तः। सरस्वती कटाक्षेण सर्वे सन्तुष्टाः भवन्ति इति मम प्रार्थना अस्ति। इदानीं भवतां मनस्सु के विचाराः सन्ति, के कान् कष्टान् अनुभूतवन्तः, कथम् इदानीं भवतां जीवने परिवर्तनम् अभवत्, भाषा इति संस्कृतभाषां प्रति भवतां विचारः कः, भविष्यत्कालं प्रति भवतां विचारः कः इत्यादि विषयान् श्रोतुम् इच्छामि। सर्वेषु वर्गेषु शिक्षकः एव वदति सर्वदा लट् लिङ्ग् लोट् इत्यादि अतः इदानीं लट् मास्तु, लोट् मास्तु, लिङ्ग् मास्तु, लङ्ग् मास्तु। अतः इदानीं भवतामेव विचारान् वयं श्रोतुम् इच्छामः। अतः प्रायः एकं गीतम् अस्ति, गीतं शृणुमः। 5 निमिषानि पूर्वम् एकं गीतं दृष्टवान् यूट्यूब् मध्ये। तद् दर्शयितुम् इच्छामि, पश्यामः वा? अन्म्यूट् करोतु, अहं किमपि न शृणोमि। श्रूयते खलु? निमिषत्रयं भवति। श्रूयते वा? श्रूयते। मम देशो भारतं, मम भाषा संस्कृतं। मम देशो भारतं, मम भाषा संस्कृतं। जन्मभूमि अस्माकं भारतं, भारतं। पुण्यभूमि अस्माकं भारतं, भारतं। भारतीय वयं, भारतीय वयं, भारतीय वयं। करणेन सर्वधर्म संस्कृता, संस्कृता। जननीयं वाङ्मयस्य संस्कृतं, संस्कृतम्। अनाद्यनन्तविश्वविहित तमसरहित कीर्ति
अस्तु रमणीयमेव अस्ति। रमणीयमासीत् प्रायः संस्कृतसप्ताहं संस्कृतदिनं निमित्तं केचन निर्मितवन्तः अस्तु इदानीं भवतां विचाराः किमपि अस्ति चेत् वयं मिलित्वा चर्चां कुर्मः अनन्तरम् अग्रिममासे पुनः सस्यं लता इत्यादि कक्ष्याः किं किं भवति इति अपि चर्चां कुर्मः प्रायः अहं वदामि एतद् अग्रिममासे सेप्टेम्बर् मासे कक्ष्यात्रयं भवति तिस्रः कक्ष्याः लता इति सस्यम् इति प्रथमस्तरः लता इति द्वितीयः स्तरः अनन्तरं मालती इति तृतीयः स्तरः सस्यं प्रवेश लता परिचयः अनन्तरं मालती इति शिक्षा तिस्रः कक्ष्याः भविष्यन्ति अतः भवन्तः सर्वे अग्रिमस्तरं गन्तुम् इच्छन्ति इति अहं मन्ये अतः गतवर्षे किम् अभवत् इत्यादि विचाराः किमपि सन्ति चेत् वदन्तु कथम् आसीत् संस्कृतं लावण्या प्रथमं भवती वदतु यूके देशे स्थित्वा कथं पठितवती संस्कृतं कथं सस्यं कक्षायां योजयित्वा पठितवती इति वयं ज्ञातुम् इच्छामः Okay, I'll mix English and Sanskrit. I can't speak fully in Sanskrit. Out of the 60 classes, I only attended once. That when I was in India. Aham India agacham tada eka kakshyam I attended. That is all. The rest of the classes, I always watched the Sasyam 1 classes and sometimes Sasyam 2 as well to revise. So Sanskritam Sambhashanam kartum always was difficult. Kashtame asit. So whenever I tried to speak in Sanskrit at home, my son was like, "What?" Kept asking. He was like, although he really liked it, he kept asking me even today, which part of the world speaks Sanskrit now? And he was very curious. He's a 7-year-old boy, so he was very curious. And yeah, so that was very inspiring. And so I really wanted to speak in Sanskrit. So it is a very nice experience that I had. And eka samvatsaram kada katam gachati iti I don't know. It was very quick, but very nice classes, and I had a very good experience. सम्यक् तो तत्र भवत्याः पुत्री वा पुत्रः वा एकः पुत्रः एक पुत्री पुत्री 1 year old पुत्रः 7 सम्यक् तत्र कुत्र कस्मिन् नगरे वसन्ति भवन्तः अबर्डीन् नगरे वसामि स्काट्लैण्ड् नगरे अबर्डीन् नगरे स्काट्लैण्ड् अस्तु सम्यक् अस्तु सम्यक् अग्रे कः तत्र अखिला भगिनी अपि आगतवती अहं यान् न दृष्टवान् पूर्वं तान् अहम् इदानीं श्रोतुमिच्छामि अखिला महोदय वदतु बेङ्गलूरुनगरतः सर्वेभ्यः नमस्कारः लावण्या महोदय एका कक्षा आगतवती अहम् एकां कक्षामपि न आगतवती आगतवती तदनन्तरम् इदानीमेव आगच्छामि सम्यक् अभवत् पठितुं सम्यक् एव आसीत् चलचित्रं दृष्ट्वा एव वयं पठितुं शक्नुमः तथैव सस्यं कक्षायाः महत्त्वम् इति अहं मन्ये एवं वा
अनन्तरं गृहकार्यम् इत्यादि अपि कर्तुं समयः प्राप्तवती वा भवती? आम्, समयं प्रातःकाले एव मम समयः नास्ति, तदनन्तरं समयः भविष्यति। तत्समये अहं गृहकार्यं पठनं सर्वं कर्तुं शक्नोमि। सम्यक् सम्यक्। इदानीं भवत्याः गृहे अस्ति वा भवत्याः अहं मम गृहे इदानीम् अस्मि। आगतवती, पुनः आगतवती। सम्यक्। अग्रे कः? करिष्मा अस्ति। वदतु भगिनि। न श्रूयते। न श्रूयते, न श्रूयते किमपि। अन्म्यूट् कृतवती एव, किन्तु तत्र किमपि यन्त्रे क्लेशः अस्ति। मुम्बैनगरे अस्तु। भवत्र तत्र परिवारे सह वसति वा तत्र? मम पत्नी, मम पुत्रः, पुत्री में भी अस्ति सन्ति, परन्तु पुत्र्याः विवाहितम् अभवत्, तत्र वसति। मुम्बैनगरे एव? मुम्बैनगरे एव, नवी मुम्बै अस्ति। अस्तु अस्तु, सम्यक्। भवान् तु अहं वाट्साप् मध्ये दृष्टवान्, भवान् सम्यक् लिखितुं प्रयत्नं कृतवान्। सम्यक्। लिखितुम् अहं किञ्चित् जानामि, परन्तु सम्भाषणविषये थोड़ा किञ्चित् अभ्यासम् आवश्यकम्। थोड़ा अभ्यासम् आवश्यक है। किञ्चित् अभ्यासः आवश्यकः। थोड़ा अभ्यासम् आवश्यक करणं, पठनं। सम्यक् सम्यक्। भवतः मातृभाषा मलयाळं वा? मम तमिळ् अस्ति, परन्तु अहं केरलाप्रदेशे आगतवान्, तो मलयाळमपि जानामि। अस्तु, मलयाळम् इति किञ्चित् भवतः भाषायां। शङ्करनारायणन् कुत्र आसीत्? तिरुनेल्वेली ओरिजिन् शङ्करनारायणन्? नहीं, हम केरला प्रदेशे आगतवान्। मम जन्म केरला में। सम्यक् सम्यक्। अनन्तरं करिष्मा, इदानीं किमपि तत्र यन्त्रपरिवर्तनं भवति वा? न भवति। अस्तु, अजय महोदय वदतु। भवान् अपि भागं स्वीकृतवान्, भवान् अपि उत्सवे सम्यक् सम्भाषणं कृतवान्। धन्यवादः। कुत्र वसति भवान्? अहं देहली नगरे वसामि इदानीं। पूर्वतः अहं नासिक नगरे वसामि। नासिक वा? नासिक। अस्माकं सन्दीप महोदय अपि तत्रैव अस्ति, जानाति वा? सन्दीप महोदय। सन्दीप महोदय जानामि। मध्ये अहं पाटलिपुत्र नगरे अपि वसामः। मध्ये अहं नासिक नगरे कार्य अकरम्। इदानीम् अहं देहली नगरे
कार्यं करोमि। अस्तु। भवतः परिवारः? मम परिवारः पाटलिपुत्रे वसन्ति। सम्यक् सम्यक्। भवान् विवाहितः वा? न महोदय, अहम् अविवाहितः। अस्तु अस्तु। अतः इदानीं भवतः संस्कृतं प्रति कः विचारः अस्ति? महोदय, अहं संस्कृते सम्यक् सम्भाषणं कर्तुम् इति इच्छामि, परन्तु like my new job, at start I was doing the classes regularly, but after the new job I have sometimes night shift also, therefore I am not able to attend classes. But I have regularly seen the videos and I have done the homework, therefore अहं लिखितुं शक्नोमि, परन्तु सम्यक् सम्भाषणं कर्तुं न शक्नोमि। उत्तमम् उत्तमं। संस्कृत भवतः परिवारे पूर्वं संस्कृतेन सम्बन्धः इत्यादि अस्ति वा? न महोदय, सम्बन्धः नास्ति, परन्तु I had curiosity to, and I wanted to learn it. Uttamam, uttamam. Without any connection ityadi, then to get a desire to learn Sanskritam, it's very praiseworthy. Bahu shlaganiyah eva. Samyak. So इदानीं दिल्ली नगरे कार्यं करोति खलु? सम्यक् सम्यक्। वेङ्कटरामन् महोदय वदतु, भवान् पूर्वं तु संस्कृतं अनेकान् परीक्षान् अपि लिखितवान् खलु? कथमासीत् लता कक्षा इत्यादि? सम्यक् आसीत् एव, परन्तु सम्भाषणं कर्तुं कष्टमेव भवति। अहं पुनः प्रयत्नमेव करोमि। हयवर्धना महोदय, सन्दीप महोदय दृष्टं लज्जाम् अस्मि, संस्कृते वक्तुं न शक्नोमि इति कारणेन लज्जाम् अस्मि। प्रयत्नमेव करोमि। एकमेव अस्ति गृहे, कोऽपि मया सह वक्तुं न अस्ति। एवं वा? अहमेव पृच्छामि, अहमेव उत्तरं ददामि। आम्, तत्र अस्ति खलु दर्पणम् इति अस्ति खलु गृहे? दर्पणम् अस्ति वा? दर्पणस्य पुरतः स्थित्वा भवतः प्रतिबिम्बेन सम्भाषणं करोतु। कुर्वन्नस्मि। सन्दीप महोदयमपि पृच्छामः, सः अपि सर्वेषां सादृशमेव आसीत् सः अपि, किन्तु इदानीं सः सम्यक् सम्भाषणे इदानीं संस्कृते कथं तस्य आसक्तिः उत्पन्नः, कथं तस्य आसक्तिः वर्धते इत्यादि विषयान् प्रायः तेन अपि पृच्छामः। सन्दीप महोदय। महोदय, अहं तु लता कक्षायाम् आसं, तर्हि महान् आनन्दम् अनुभूतवान्। सर्वे सहपाठिनः अपि सम्यक् आसन्। प्रायशः अधुना सस्यंतः लतापर्यन्तं सर्वे वयम् एकत्रिताः अभवं। तर्हि अहं तु महान् आनन्दम् अनुभूतवान्। अनन्तरं संस्कृतं प्रति तु आसक्ति बहुषु
वर्षेषु पूर्वमेव आसीत्, परञ्च संस्कृतभारत्याः सम्पर्कः आगतः विगतेभ्यः द्वाभ्यां वर्षाभ्यां पूर्वं। तर्हि तस्मात् अनन्तरं संस्कृतस्य कार्यं मम किञ्चित् झटिति अग्रे गतं। तर्हि तदनन्तरं सस्यं कक्षायां पञ्जीकृतवान्। सस्यं कक्षा मूलभूता आसीत् मम कृते। तत्र सम्यक् वस्तुतः सा आधारभूता कक्षा एव आसीत्। तर्हि सर्वं व्याकरणं वा यत्किमपि भवान् यथा पाठितवान् तर्हि सम्यक् मम शिरसि स्थितवान्। तदनन्तरम् अहं तस्मात् तस्य उपरि एव यत्किमपि भवनम् इति वक्तुम् इच्छामि। यत् बेस् इत्युक्ते सम्यक् भवति, अतः तस्य उपरि भवनं किञ्चित् दृढं भवति। अतः तथा सस्यमस्य कार्यं मम कृते बहु सुलभम् अभवत्। अनन्तरं तु लता मध्ये तु सम्यक् एव जातं सर्वं। मम चिन्तनमस्ति यत् संस्कृते किमपि अग्रे अपि सम्यक् कार्यं यदा अहं कर्तुं शक्ष्यामि तर्हि वरं भवति। यथाशक्ति यथा यावती बुद्धि तावत् कार्यम् अहं कर्तुम् इच्छामि। अधुना तु संस्कृतभारत्यां किञ्चित् दायित्वमस्ति, अतः तत्र सम्भाषणशिबिराणि तदनन्तरं साप्ताहिकमेलनमपि स्वीकरोमि। किञ्चित् पाठयामि अन्यान् अपि। एकः मनसि विचारः अस्ति मम यत् सम्भाषणकौशलं वयं सर्वे कथं अस्माभिः सम्भाषणकौशलं वर्धनीयम् इति एकः प्रश्नः अस्ति। तर्हि सर्वे बुद्धिमन्तः, सर्वे कुशलाः, तर्हि कथं सम्भाषणकौशलं वर्धितुं शक्नुमः? तर्हि प्रथमः उत्तरः मम मनसि यत् आगतः तदस्ति, संस्कृतेन एव सम्भाषणं वयं सर्वे कुर्मः। यथा दोष भवति, यत्किमपि दोष भवति, चलति, चिन्ता नास्ति। दोष भवति चेदपि वयं सर्वे संस्कृतेन एव वदामः, परस्परं संस्कृतेन एव वदामः। यदा वयं सस्यं कक्षा अभवत्, अनन्तरं लता, अनन्तरं मालती, अनन्तरं यत्किमपि पण्डित अभवन्, वैयाकरणमपि अभवन्। वैयाकरणं यदि वयं सर्वे यदि भविष्यामः तर्हि किमपि नास्ति लाभः। कारणमस्ति सम्भाषणं। सम्भाषणं यावत्पर्यन्तं वयं सर्वे न कर्तुं शक्नुमः तावत्पर्यन्तं भाषायाः तथा प्रभावः नास्ति। यत् संस्कृते अस्ति सर्वं ज्ञानं, तस्य लाभः सर्वं प्रायशः न स्वीकर्तुं शक्नुमः इति मम विचारः अस्ति। तर्हि यदा वयं सर्वे तथा कुर्मः चेत् वरं भवति। सर्वेषां, यथा वेङ्कटरामन् महोदय उक्तवान्, मम गृहे कोऽपि नास्ति, मम गृहे अपि कोऽपि नास्ति। मम गृहे सर्वे संस्कृतस्य शत्रवः अत्र सर्वत्र शत्रवः अस्ति। मम पुत्रः विचार करोति, मम पिता अधुना उन्मत्त भवति, इस् क्रेजी, उन्मत्त भवति, किमपि सः संस्कृत किमर्थं पठति, अतः संस्कृतस्य किं प्रयोजनम् इति सः चिन्तयति। अतः गृहात् एव प्रथमं कार्यं करणीयं। परञ्च एषादृशी स्थितिः अधुना अस्ति, सर्वत्र अस्ति। अतः यदा वयं सर्वे संस्कृत अनुरागिणः मिलित्वा संस्कृतेन वदामः चेत् सर्वेषां कृते वरं भवति, सर्वेषां कृते वरं भवति। एकः अवसरः सर्वेषां प्राप्नुमः यत् अस्तु, संस्कृतेन घण्टाद्वयं, सप्ताहे घण्टाद्वयं संस्कृतेन वक्तुं शक्नुमः, यत्किमपि दोष भवति चिन्ता नास्ति इति तथा अस्ति। तर्हि सर्वेषां महोदय, जयकुमार महोदय, भवान् अथक परिश्रमः कृतः। तर्हि भवद्भ्यः अहं सादरं सहृदयं धन्यवादान् समर्पयामि। बहु सम्यक् कार्यं महोदय करोति, अग्रे अपि करिष्यति इति तु नास्ति कोऽपि सन्देहः। तर्हि भवद्भ्यः कृते अहं धन्यवादान् समर्पयामि। अस्तु, सर्वे सहपाठिभ्यः अपि धन्यवादान् समर्पयामि, यत् बहु आनन्दं, बहु
सौकर्यं सर्वेषां कृते बहु सौकर्यम् अहम् अनुभूतवान्। अस्तु, धन्यवादः। सम्यक् सम्यक्। अतः एकः तु विचारः अस्ति, सम्भाषणं कर्तुम् अवकाशं प्राप्नुमः प्रथमं। यदि गृहे कोऽपि सम्भाषणं न कुर्वन्ति तर्हि कथम् इति प्रश्नः अस्ति खलु। इदानीं तु लाक्डौन् अस्ति, गृहस्य गृहात् बहिः अपि गन्तुं न शक्नुमः। अतः प्रश्नः सर्वैः एषः प्रश्नः प्रष्टव्यः। कः इत्युक्ते आन्लैन् माध्यमे यथा वयम् अत्र मिलितवन्तः, अत्र इदानीं मिलन्तः स्मः, यदा तदा मिलामः वा, प्रायः सप्ताहे एकवारं वा सप्ताहद्वये एकवारं वा, एवम् एतादृशः प्रायः मिलित्वा किमपि वक्तुं शक्नुमः वा, अस्माभिः जीवने ये अनुभवाः अभवन् तेषां प्रति वा कथां वक्तुम् इच्छामः, किमपि यत्किमपि इत्यादि कर्तुं शक्नुमः। सार्धघण्टा वा, सार्धघण्टा अपि 30 निमेषानि पर्याप्तं। 30 निमेषानि आरम्भं कुर्वन्तु। एकः किमपि वदति, अन्यः किमपि वदति, 3 4 5 जनाः किमपि वदन्ति, समाप्तं कुर्वन्तु। 30 निमेषानि एव। एवं कर्तुं चिन्तनं कर्तुं शक्नुमः। किम् इत्युक्ते, कक्षा अस्ति, सार्ध 1 घण्टा, सपाद 7 पादोन 7 सपाद 8 पर्यन्तं कक्षा भवति। सार्ध 1 घण्टा अधिकमस्ति खलु, अधिकमेव अस्ति। अतः एवं चिन्ता अस्ति। किन्तु इदानीं रात्रौ सार्ध 9 10 पर्यन्तं शीघ्रं मिलित्वा शीघ्रं किञ्चित् सम्भाषणं कृत्वा निद्रां कुर्मः, सन्तोषेण निद्रां कुर्मः। एवं निद्रायामपि स्वप्नावस्थायां संस्कृतेन एव सम्भाषणं वयं प्रायः कुर्मः इति अपि विचारः अस्ति। अतः एवं चिन्तां कुर्वन्तु। कृत्वा किमपि उत्पन्नः भवति। अनिल महोदय वदतु, भवान् यू हैव बीन म्यूटेड फॉर अ लॉन्ग टाइम। वदतु किमपि, कथम् आसीत् कक्षा? भवान् वीडियो इत्यादि समूहं कृत्वा सम्यक् कृतवान्, वदतु। अहं बहवः आनन्दः भवति। अहं गणित अति प्रेम अस्मि। सो अहं श्रुत्वा गणित संस्कृत अनेका श्लोका अस्ति, अहं न जानामि। सो संस्कृत पठनीय, अहं श्लोका अध्ययनं करोमि। अहं सीक्रेट, व्हाट यू कॉल सीक्रेट, रहस्यम् अनेक रहस्य जानम् इच्छति। एंड अहम अनेक दर्शन अध्ययनं करोति, जैन दर्शनम एंड अभी भगवत गीता। सो अहम एबल टू अहम समान दृश्यामि अनेक अहम मतलब अहम संस्कृत किंचित न जानामि। इदानीं संस्कृत
एव एवं पठनं शक्नोमि एंड किंचित किंचित श्लोक अर्थं जानामि एंड अहं वक्तुं प्रयत्नं करोमि अहं न अहं वक्तुं बहु इच्छामि सो अहं प्रयत्नं करोमि मम आचार्य संस्कृत नास्ति तु नास्तितः पंडितः बहु पंडितः अस्ति सो सः मम प्रेरणा अस्ति उत्तमम् उत्तमं कुत्र अस्ति सः इदानीं स्वर्गलोके अस्ति दिवङ्गतः दिवङ्गतः सः अनेकान् पुस्तकानि लिखित्वा अनेकान् संस्कृतपुस्तकानि हिंदी ट्रांसलेशन करोमि एंड सो अहं पुस्तकानि पठामि संस्कृत हिंदी ट्राई टू मैच एंड आई एम प्रयत्नं करोमि टू अंडरस्टैंड एंड सम्यक् सम्यक् भवतः गृहे परिवारे पूर्वं किमपि संस्कृतविषये आसक्तिः आसीत् वा पंडिताः एवं नास्ति बट दर्शनानि आसक्ति अस्ति सो अनेक दर्शनानि पठित्वा सो my पितामही अनेक ज्ञानी भवति she has given lot of inspiration to me to प्रेरणा अनेक प्रेरणा ददामि सा अपि जीविता अस्ति वा आम् आम् सा एकानवति वर्ष भवति उत्तमम् उत्तमम् उत्तमं भवान् तु बेङ्गलूरुनगरे एव अस्ति खलु आम् बेङ्गलूरुनगरे वा भवान् न भवान् कोलकाता नगरे वसति कोलकाता अहं जन्म बंगाल प्रदेशे अहं शिक्षा बंगाल प्रदेशे पर्यन्तं देन् वारंगल पर्यन्तं देन् बैंगलोर नगरे वसामि इदानीं बेङ्गलूरु नगरे अस्ति इदानीं कोलकाता पितामही कोलकाता नगरे अस्ति अहं भवान् बेङ्गलूरु नगरे सम्यक् भवतः परिवारः भवतः बैंगलोर नगरे भार्या अस्ति एक पुत्र अस्ति एका पुत्री अस्ति पिता इदानीं हैदराबाद नगरे अस्ति मम भ्राता अनुजः अस्ति सम्यक् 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 सो तत्र उक्तवान् खलु अजय महोदय नासिक संदीप महोदय अपि नासिक नगरे एव वसति अतः सः तत्रैव संस्कृतभारत्याः कार्यक्रमे मग्नः अस्ति शिबिराणि चालयति इत्यादि भवान् अपि नासिक नगरे आसीत् खलु अजय महोदय एकवर्षपूर्वः अहं नासिक नगरे सः संदीप महोदय अस्माकं लता कक्षा अध्यापकः अस्ति वा
हा हा आम् हरिप्रिया भगिनी भवती अस्ति वा तत्र न दृश्यते अत्र सो पश्यतु अत्र प्रथमं सस्यं कक्षां हरिप्रिया भगिनी पाठयति अनन्तरं लता कक्षां सन्दीप महोदयः पाठयति अनन्तरं तृतीयं स्तरं मालती कक्षां हयवर्ध महोदय पाठयति अतः ते अपि शनैः संस्कृते आसक्तिः वर्धते कः वदति हरिप्रिया वा न श्रूयते किमपि करिष्मा वा न न न उक्तवती किमपि आम् सन्दीप महोदय लता कक्षां पाठयति अतः अनिल महोदयस्य प्रश्नः आसीत् गतसप्ताहे लता कक्षा कदा आरभ्यते इति तस्य कदा आरभ्यते भवन्तः सर्वे एव वदन्तु कदा अहम् उत्तेजिता भवामि अहं भोजनं न अहम् अन्म्यूट् मध्ये अस्मि इदानीं भवान् यदा कः वदति न श्रूयते कृष्णा महोदय अमेरिकादेशतः सः अपि सस्यं कक्षां स्वीकृतवान् तस्य विचारान् शृणुमः इदानीं भवतः प्रथमं भवतः पादं कथमस्ति सर्जरी इत्यादि अभवत् वा Yes, yes, sir. I just had, I mean, a couple of weeks ago, I got they went for arthroscope because it's, I'm having almost like a soccer ball, the right knee. So it's getting swollen. Yeah, it's getting swollen, and you have to go to the emergency because I thought it's a blood clot or something. So luckily it was not. So they wanted to know what's causing it. So it's yesterday I got the news saying that doctor spoke to me. It's funny because I mean I should not say funny because he wanted to know what is causing it because he knows something is causing it. So he went there and did the arthroscope and sent the tissue because the blood report was high. So they don't know what is causing it. So they took the piece of it from the inside and they sent it for pathology. And yesterday, I mean, the day before yesterday, they called me and said, pathology, the lab lost my sample, so there's no way I can know what's going on. So they've lost the sample, so I'm back to square one. So. किन्तु अन्यम् एकं sample स्वीकुर्वन्ति वा ते? Not now because they cleaned something, so the swelling has gone down. So the doctor wants to see for some time, see if it comes back up. Then he may have. That's the only way he has to go in and then take a sample again. सम्यक्. So इदानीं भवतः जीवने कथम् इदानीं संस्कृतं किमर्थं स्वीकृतवान्, पठितुं किमर्थम् इष्टवान्, इदानीं किम् अभवत् सस्यं कक्षाम् अनन्तरं भवतः विचाराः के? I'm enjoying every bit of it, sir. Yeah, because I'm from an Orthodox family, mother's side. I remember those days, I mean, like when I was very young, 6 years old, 5 years, my mom used to let me sit, and then summertime, she used to make me read Raghuvamsham, Kumar Sambhavam, and all these things. Telugu letters. But I don't remember all of them, but the Sanskrit words, yes, very familiarity. And been doing for ages like regular routine rituals, Sandhya Vandanam and all. That's one of the reasons I wanted to take the class so that I can
enjoy the meaning of it. But now I wanted to grow further and then learn more about it. That's one of the, and I can't speak like the others, so I'm listening to them and then trying my best to catch up. But I will reach there. That's a challenge for myself. I am going to, because if someone else can do, I can do. A bit late, but I will be there. So. Satyam, tadeva. Yes. That is a samyak bhavatah. The by hearting is the only piece I can't. I have to change my methodology. They like Sabda Manjari and all. I really don't want to by heart them, but that's the only way you can get the more read and read and read. That's where I'm kicking myself that don't go that way and then start by hearting them, so that until you get used to it. That's what I'm trying to do. So that's the Anvaya Rachana is a big nightmare for me all the time. So I'm trying to, it's a mental block. Not that I can't do, because when I'm on the class, I can't do like it's like a frozen piece. But when I want to do while reading, while going through the actual videos, I'm okay there. So I'll try my best. To add to Krishna Mohodaya, in fact, I am also very bad at mugging up. So finally, I figured out a logic in mugging up the tables. And with that logic, now I am able to remember it. Then Mohodaya, I have to take, I'll be bugging you. You'll be taking one-on-one class for me. Another trick I did, see, a lot of times we do counting. So I have made a practice now that I count in Sanskrit only. I don't count in any other language. Awesome. So for example, I walk and other things. So while walking out, I do counting like 1 to 100. And so now the whole counting is like totally in my head. Unconsciously also I can speak out. So I did some of these tricks like that. Samyak. Yada samayam yada ghatim pashyati tada kaha samayah iti manasi 9:30. 9:30 mastu सार्धनववादम् इति एकवारं सार्ध-एकवादम् इति सम्यक् तदैव सम्यक् शारदा भगिनी वदतु मधुरै नगरतः शारदा नारायणन् अहमपि संस्कृतेन भाषणं कर्तुम् इच्छामि मम गृहे एव कोऽपि नास्ति संस्कृतेन भाषणं कर्तुं कोऽपि नास्ति हेलो श्रूयते सम्यक् श्रूयते अतः केन सह सम्भाषणं करोति भवती अर्पणमेव ईश्वरेण सह मम पुत्रेण सह सम्भाषणं करोमि कुत्र अमेरिकादेशे राम सह सम्भाषणं करोमि सः अपि सम्यक् वदति खलु सः पाठयति अपि इति मन्ये पाठयति न पठति पाठयति न मम daughter-in-law she is also no सा अपि संस्कृतम् एव वक्तुं भाषणं कर्तुम् इच्छति संस्कृतसन्देशः पत्रिका should get it Venkataraman महोदय प्रतिदिनं what that mobile phone Venkataraman महोदय सह अहं सम्भाषणं करोमि उत्तमं प्रतिदिनम् एकं 10 निमिषान् सम्भाषणं करोमि सम्यक् विचाराः एवमेव प्रयत्नं
भवान् यदा कुर्यामः। संस्कृतं वार्ता न जानामि तदा वार्ता वा आङ्ग्लवार्ता वा उपयुज्य हैब्रिड् संस्कृत वक्तुं शक्नोमि। hybrid Sanskrit न इच्छामि शुद्ध संस्कृत एव भाषणं कर्तुम् इच्छामि। सम्यक् सम्यक्। गङ्गोत्री कथमस्ति भवती? वयं सम्यक् actually I'm at loss of words suddenly. मधुरै नगरे अस्ति खलु अहमपि भवती अपि? बहु मैसूर् नगरे अहम् अस्मि। मैसूर्। अहमपि बहु आनन्दम् अनुभवामि and it's like I feel privileged actually. Just like I don't know, I'm not able to speak suddenly, I'm sorry. I have learned a lot and really like everybody is so inspiring. I got exposed to Sanskrit during my school days and just like all of you said, like all the teachers and the students, they are very inspirational when they get into studying Sanskrit. So we learn a lot. We get exposed to so much when we study Sanskrit. And not only in terms of just learning the language, but even the health benefits, and there are so many things that come along when we study Sanskrit. I'm able to write well, but Sambhashanam, that is an issue for me as well. Like I don't know whom to practice it with. भवत्याः पुत्रः तत्र अस्ति, तेन सह सः उत्सुकः अस्ति संस्कृतं श्रोतुम् and ताम् आनयतु अत्र। हलो, कथमस्ति भवान्? नमस्ते। नमस्कारं सुन्दर। नमस्कारं। उन पेर என்ன? ராகவன். ராகவன் என்ன பண்ற? ஃப்ரீயா சுத்தின்னு இருக்கேன். ஃப்ரீயா சுத்தின்னு இருக்கியா? ஃப்ரீயா சுத்தின்னு இருக்கான். அட என்னாச்சு? ஏன் இப்படி எப்படி யாரும் உன்னை ஃப்ரீயா ஆக்கினா இப்படி? ஸ்கூல் எல்லாம் இல்ல. ஸ்கூல் இல்ல. अहं तस्मै पाठयितुं प्रयत्नं कृतवती। सम्यक्। गृहे तु श्लोकान् इत्यादि सः वदति। सः वदति, आदित्यहृदयं वदति। सम्यक् सम्यक्। ராகவன் எந்த கிளாஸ்ல இருக்க நீ? கேக்கல, என்னது? Third standard. பெரிய ஆளாயிட்ட நீ, பெரியவனாயிட்ட நீ இப்போ. Seeing me, he is getting inspired. सः पठितुम् इच्छति। अहम् अध्ययनं कृतवती so that I can teach him well and I can do it in a systematic manner, because teaching children is not same like studying with peers, right? So अहं प्रयत्नं कृतवती तस्मै कीदृशम् अहं पाठयितुम् इति। तत्र मैसूरुनगरे सुनीता भगिनी अपि तत्रैव अस्ति। प्रायः यदि लाक्डौन् समाप्तं भवति यदा, तदा प्रायः मिलित्वा अपि तत्र अनेके बालकाः बालिकाः अपि सन्ति तत्र। तत्र अतः प्रायः तत्र किमपि कार्यक्रमम् आरम्भं कर्तुमपि शक्नुमः। चिन्तयामः। अस्तु महोदय। अनन्तरं संस्कृत भारती बालकेन्द्राणि अपि चालयन्ति। तर्हि तत्र मैसूरुनगरे अस्ति वा चेत् किञ्चित् पश्यतु, प्रायशः सन्ति। अस्तु महोदय। प्रायः भवान् अपि यदि महोदय यदि किमपि जानाति तर्हि तया सह आम्, बालकानां कृते तु बालकेन्द्राणि एव। बालकेन्द्र। अस्तु सत्यं। सम्यक् सम्यक्। सुनीता भगिनी कोलम्बस् नगरतः, कथमस्ति सर्वं तत्र? सम्यक् अस्मि।
I also have the same difficulty as some of the people here too. मास्तु मास्तु Some of भवती it answer. भवती सम्यक् सम्भाषणं करोति एकं अहं प्रयत्नं अहं करोमि. कार्यक्रमं दृष्टवान् श्रुतवान् अपि I know Sandeep Mahodaya, Ahivard Mahodaya, Bahu Protsaham, they give a lot of encouragement for us to do Sambhashanam in Sanskritam. Parantu aham सम्यक् सम्भाषणं न कर्तुं शक्नोमि. गृहे सर्वं कुशलं वा? माता कथमस्ति? माता कथमस्ति? Mata is okay. She's undergoing the treatment. She's okay. Mama experience with Lata. I found Sasyam more easy. Saralam. It was easy, but Lata was more stressful for me, maybe for personal reasons. I don't know why. But I always used to stress out on Thursdays. And then I used to share that with my younger son. And this is the only class I stress out so much. And you're doing it on your own, man. Doing it on your own. See, saha satyam vadati. So you're stressing yourself on your own. Nobody's causing that stress for you, is what he meant. सः ज्ञानी अस्ति आम् तद् सत्यमेव परन्तु अहं संस्कृतं I want to learn. I don't want to give up. इदानीं लता पठित्वा इदानीं भगवद्गीतायां वयं पठामः भगवद्गीतां सो तत्र कथं भवत्याः अनुभवः कथम् अस्ति कक्षायां यदि भगवद्गीता श्लोकाम् इत्यादि because of Sanskrit knowledge, they are easy. Anvaya, when we are teaching, we do Anvaya ourselves. So that is easy. The process of doing Anvaya has become easy from Sasyam to Lata. That journey is easy. सत्यं तत्र इदानीं कोलम्बस् नगरे एकं शिबिरम् अपि आसीत् खलु आसीत् वा भविष्यति वा नास्ति but there's Sanskrit Bharati people who are here. We are trying to have a shibir. वयं सर्वे एकवारं शिबिरं we went, but that was basic, very basic. After that we didn't have any. किञ्चित् कालं पूर्वं प्रायः सप्ताहद्वयं पूर्वं last year एक वर्ष एवं वा 1 year before. इदानीं सप्ताहद्वयं पूर्वं किमपि ईमेल् दृष्टवान् खलु एकं शिबिरं तत्र शनिवासरे रविवासरे इति न आसीत् वा I don't remember seeing. Columbus नगरे कोलम्बस् नगरे मास्तु प्रायः ऑनलाइन शिबिरम् आसीत् वा ऑनलाइन शिबिरं we registered wait list एवं वा अस्तु अस्तु we couldn't get in. सम्यक् सम्यक् but all the sahapatis are very very knowledgeable and they encourage each other so much. So I have learned a lot from Sandeep Mahodaya and Ahivard Mahodaya. Bahut dhanyawadaha both of you, all of you actually, the whole class, Sharada Mahodaya, Venkatraman Mahodaya, everybody. Actually it's a Sanskrit family I have, an online Sanskrit family. So that is an asset that I have and I feel good about. Samyak. They all helped a lot. Very helpful set of students. लक्ष्मण महोदय भवान् कुत्र अस्ति इदानीं भारतदेशे अस्ति खलु न श्रूयते पुनः आं महोदय अहम् इदानीं चेन्नैनगरे अस्मि 5 निमिषाः पूर्वं बहु वृष्टिः अभवत् इदानीं अहं न जानामि ध्वनि श्रूयते इति वृष्ट्याः ध्वनि अहमपि लताकक्षायाः बहु ज्ञानं प्राप्नोमि
मम रिग्रेट् इति अहं समाप्तं कर्तुं न शक्यते इति परन्तु प्रयत्नं करिष्यामि होम्वर्क्स् गृहपाठाः कम्प्लीट् कर्तुं प्रयत्नं करिष्यामि सन्धि कक्षाः अहं बहु एन्जाय् कृतवान् अन्वयरचना बहु मह्यं बहु कष्टः अभवत् कृष्णमहोदय उक्तवान् अन्वयरचना सस्यं कक्षायाः अन्यरचना बहु कष्टः इति लता कक्षायाः अन्वयरचना बहु कष्टः परन्तु प्रयत्नम् अहं करिष्यामि करणीयम् अन्वयरचनाः प्रयत्नं करणीयम् भवतः कृते बहु धन्यवादः वीडियोस् दृष्टवान् लैक् त्रीणि चत्वारि मासाः अहं क्लास् अटेण्ड् न कृतवान् यूएस् टैम् वर्कर् करणीयं लैक् रात्रि समये परन्तु प्रायः मोस्ट् वीडियोस् अहं दृष्टवान् सो दट्स् संस्कृतं ज्ञानं प्राप्तुं प्रयत्नं करोमि करिष्यामि अपि सम्यक् धन्यवादः भोः भवान् अपि तत्र कक्षायाः गृहपाठपत्राणि संशोधनार्थं साहाय्यं दत्तवान् अनेके साहाय्यं कृतवन्तः अतः तेभ्यः अपि मम धन्यवादाः सम्यक् इदानीं प्रायः यूएस् टैम् मध्ये एव भवान् कार्यं करोति इति मन्ये खलु रात्रौ एव वा किञ्चित् कालं त्रिवादने वा द्विवादने पर्यन्तं कार्यं करोमि प्रतिरात्रौ अस्तु प्रतिरात्रौ परन्तु स्लोलि डिक्रीस् करिष्यामि पूर्वं त्रिवादनतः अस्ति अधुना इदानीं काले द्विवादनम् अथवा एकवादनं नास्ति बट् एकवादनं स्लोलि लैक् मन्दं डिक्रीस् कर्तुं प्रयत्नं करोमि सम्यक् सम्यक् धन्यवादः भोः भानुमहोदय कथमस्ति भवान् अहं सम्यक् अस्मि महोदय वदतु हैदराबाद् नगरे अस्ति वा भवान् आम् भवान् अपि यूएस् इत्युक्ते अमेरिका काल समये कार्यं करोति वा आम् द्विवादनं वा त्रिवादनं भवति प्रतिरात्रौ अस्तु अस्तु सो भवतः विचाराः के अनुभवः किम् यथा सुनीता महोदया उक्तवती एतत् मम द्वितीयं वा तृतीयं कुटुम्बं समानमस्ति मम स्वस्य कुटुम्बम् एकमस्ति मम हैकिंग ग्रुप् अपि एकं कुटुम्बं समानमस्ति संस्कृतं ग्रुप् गणमपि तृतीयं कुटुम्बं समानमस्ति अहं प्रथमं तु संस्कृतभारती द्वारा संस्कृतपाठनं पठनम् आरम्भं कृतवान् तत्र किञ्चित् मन्दं मन्दं चलति गतसंवत्सरं कावेरीशिबिरे लक्ष्मण महोदय मम परिचयं भवन्तं प्रति कृतवान् एक वर्षपूर्वं भवन्तम् अहं मिलितवान् आन्लैन् द्वारा आन्लैन् माध्यमे
तदनन्तरं मम संस्कृत ज्ञानं सडन्लि इन्क्रीस् अभवत् अन्वयरचनाद्वारा केचन गृहकार्याणि द्वारा कष्टमेव अनुभवं प्राप्तवान्, परन्तु तत् कष्टं द्वारा एव इदानीं किञ्चित् ज्ञानं प्राप्तवान्। तस्मात् भवतः बहु बहु धन्यवादाः महोदय। सम्यक् सम्यक्। भवान् अपि भवतः कार्यालये अपि कार्यं बहु कठिनम् अस्ति, इत्युक्ते दीर्घकालं कार्यं कृत्वा अपि अत्र संस्कृतकक्षायां योजयित्वा कष्टमेव अनुभूतवान् खलु भवान्? आम् महोदय। आम्। आङ्ग्लभाषायाम् उच्यते खलु नथिङ्ग् वर्थ्वैल् इस् ईज़ी इति। नथिङ्ग् वर्थ्वैल्। आम् आम्। भवतः परिवारः? संस्कृतज्ञानं definitely is worthwhile for everybody. That is my heartfelt opinion. So I am willing to do whatever it takes. तमाम् तमाम्। तत्र गिरि आरोहणं कुत्र, हैदराबाद् नगरे कुत्र अस्ति? मौलाली इत्यादि कुत्र गच्छति? हैदराबाद् नगरे नास्ति महोदय। यदि वयं अहम् अमेरिकादेशे आसं तदा एव कृतवान्। प्रति शनिवारम् अस्माकं कार्यमस्ति, प्रातः उत्थाय स्नानं कृत्वा पर्वतारोहणं करणीयम्। आदिनं प्रचलति 10 वा 12 वा 15 मैल् पर्यन्तं प्रति शनिवासरे करिष्यामः, कृतवन्तः। तद्वारा एव एकं परिवारं समानम् अभवत्। सम्यक् सम्यक्। अस्तु, विद्या भगिनी अस्ति वा तत्र कोयम्बत्तूर् नगरतः? नमस्ते जयकुमार जी। न दृश्यते, भवतः चित्रं न दृश्यते। कनेक्शन बहु एवं वा? वेरी वीक। ओ ओके, या आई एम कनेक्टेड। वदतु वदतु। दृश्यते, सम्यक्। वदतु, कथं प्रचलति सर्वम्? अमृता यूनिवर्सिटी मध्ये महाविद्यालये कार्यं करोति भवती, प्रोफेसर् अस्ति, कंप्यूटर साइंस खलु? कंप्यूटर साइंस बहु सम्यक् अस्ति। कार्यं बहु अस्ति, ऑनलाइन क्लासेस अस्ति, अतः lot of adjustments to transition to the online classes. कष्टमेव कष्टमेव। अध्यापकानामपि कष्टमस्ति, छात्राणामपि कष्टमेव। पूर्वं किमपि अभ्यासः नास्ति खलु, नूतनः परिस्थितिः अस्ति। यदि अहम् एककक्षा चलति चेत् किञ्चित् कनेक्शन अस्ति। It's just like talking to some strangers, so it's very difficult. स्ट्रेंजर्स् इत्युक्ते भवत्याः छात्राः एव खलु, ज्ञाताः छात्राः, those whom you know. ज्ञाताः छात्राः अस्ति चेत् pretty easy.
अस्तु इदानीं लाक्डौन् समये तत्रैव भवत्याः क्याम्पस् महाविद्यालय क्षेत्रे एव सर्वे स्थिताः खलु? भारते लाक्डौन् अस्ति, तमिळ्नाडु देशे प्रदेशे लाक्डौन् अस्ति, कोयम्बतूर् नगरे लाक्डौन् अस्ति, अमृता महाविद्यालये एक बहु लाक्डौन् अस्ति। अहं बहिः न गन्तुं शक्नोति, बहिः अन्तः न आगच्छति, किमपि न आगच्छति, अतः बहु स्ट्रिक्ट् अस्ति। स्ट्रिक्ट् अस्ति। अन्नं भोजनम् इत्यादि कुत्र तत्र भवनम् अस्ति वा गृहे एव वा? all items they bring, so I mean गृहे भोजनं वयं पाचकं अहं न करोति, मम माता पाचकं करोति, परन्तु vegetables, the agachati, they bring it from outside. Every alternate days there is everything that is brought to the campus. उत्तमम् उत्तमम्। अस्तु, इदानीं सरस्वती किमपि वक्तुम् इच्छति वा? कोलम्बस् नगरतः, अमेरिका देशतः। नमस्ते जयकुमार महोदय, सर्वेभ्यः नमस्कारः। प्रथमं मम धन्यवादः। अहं शनैः शनैः संस्कृतं पठामि, लिखामि। मम पति गतमासे भारतदेशतः आगतवान्। इदानीं स्वल्प सुलभं भवति। मम पुत्री अपि हाई स्कूल पूर्णं कृतवती। इह कॉलेज महाविद्यालयं गन्तुं प्रयत्नं कृतवती। महाविद्यालयमपि इदानीं प्रायः ऑनलाइन माध्यमे एव भवति खलु सर्वत्र। अतः सा अपि गृहे स्थित्वा एव महाविद्यालयं पूर्णं करोति। अहं कार्यमपि गृहतः करणीयं। बहु कार्यम् अस्ति कार्यालये। So yeah, because of that अहं यतः अहं भगवद्गीता कक्षा गन्तुं न शक्नोमि, वीडियो मार्गे शृणोमि। एवं वा? सम्यक् सम्यक्। भारतदेशे परिवारः सर्वे कुशलः खलु? आम्। गतवारं मम पति पितृजः मृत्यति। एवं वा? एवं वा? कोविड या 85 वर्षं 85 years old. कुत्र सः आसीत्? विशाखपट्टनम्। आम्, तदेव सर्वे इदानीं किञ्चित् सावधानेन जीवनं कुर्वन्ति। The thing is, it's so bad. Even my sister's father-in-law died, and in Chennai, and nobody can, even his son or eldest son
He's just 2 kilometers. They live in, he used to live in Kodambakam, but his son is in Vadaparni. He couldn't come and see him. The corporation people won't let him, and then they did all the samskaram. I mean, the cremation, it's like a group kind of a thing, right? And couldn't even do the final rites till now because no priests are available. It is like that everywhere. It's so sad. And they are demanding so much money also. I feel so bad that they are using the situation to loot money from people. Asking like 50,000 lakh, like that. दुःखविषयः एव अस्ति. तमिळ्नाडुराज्ये तु किं वक्तव्यम्, अत्र तु जनाः राक्षसाः सन्ति. Otherwise, everybody, others are fine. सम्यक्. अस्तु, इदानीं प्रायः हरिप्रिया भगिनी अस्ति. भवती श्रूयते वा भगिनी? श्रूयते महोदय. अत्र अन्तर्जालः किञ्चित् सम्यक् नास्ति अत्र. अस्मिन् समये सर्वे अन्तर्जालस्य उपयोगं कुर्वन्ति. सस्यं कक्ष्यायाः समये प्रातःकालः 4 किल, तदा कोऽपि न उत्तिष्ठन्ति, अतः चिन्ता नास्ति. इदानीं तत्र समयः किमस्ति, कः अस्ति? इदानीं 7 वा? सपाद 8. कुवैट् राज्ये, कुवैट् देशे. अस्तु, हरिप्रिया भगिनी इदानीं सत्स्यं कक्षां पाठयति. अग्रिम मासमारभ्य किमपि विचाराः सन्ति वा हरिप्रिया भगिनी? किमपि नास्ति. गतसंवत्सरं सम्यक् आसीत्, इदानीम् अहं न जानामि. सम्भाषणस्य कृते अहम् एकं गणं वाट्सप् माध्यमेन आयोजितवती. किन्तु तत्रापि सरस्वती, स्वप्ना, अनिलमहोदय एव वदन्ति. अन्ये सर्वे तूष्णीं तिष्ठन्ति. अहं न प्रतिदिनम् एकं विषयं ददामि. यदि अहं न ददामि तदा लक्ष्मण महोदयः मां मेसेज् प्रेषयति, अद्य कः विषयः इति. सम्यक् प्रयत्नः अस्ति. विषयः तु सुलभः एव. ह्यः तु अहं प्लास्टिक् विषयं दत्तवती. तावदेव सरलाः विषयाः. प्रतिदिनं वयं कथं जीवनं यापयामः, तत्र के वस्तूनि उपयोगं कुर्मः, तथा एव. तदापि वक्तुं सर्वे बहु चिन्तयन्ति. यदि वयं प्रयत्नं न कुर्मः कथम् आगच्छति? आम्, सत्यमेव. अग्रे प्रायः किमपि अन्यः विचारः किमपि अस्ति वा? भवतः विचारः सम्यक् एव अस्ति. प्रतिदिनं किमपि वदतु इति. सम्यक्. सन्दीप महोदय इदानीं केवलं 5 अथवा 6 वाक्यानि 5 अथवा 6 वाक्यानि एव वक्तव्यं, तदपि न वदन्ति. समयः नास्ति भगिनी, समयः नास्ति. एकं वाक्यमेव वक्तव्यम् इति वदति. एकं वाक्यमेव. मम नाम कृष्णा. समाप्तं. समयः अस्ति वा इदानीं?
अहम् एकं वाक्यमेव वदामि इति। तदपि मया तत्र तेषां रिक्वेस्ट् कृतवती, न्यूनातिन्यूनं द्वित्राणि वाक्यानि वदन्तु, तदापि न। किमपि कुर्मः। सन्दीप महोदय इदानीं लता कक्षां चालयति अग्रिममासे, अतः तस्य अपि किमपि वक्तुम् इच्छति वा सन्दीप महोदय? अहं चिन्तयामि महोदय यत् 1 सेप्टेम्बर् तः कक्षा आरम्भं कुर्मः। प्रति मंगलवासरः समय तथा एव पादोनसप्ततः सपाद 8 पर्यन्तं वा सार्ध 8 पर्यन्तं। तर्हि 1 सेप्टेम्बर् तः आरम्भम् आरप्स्यते कक्षा, लता कक्षा। अस्तु, वयं तस्मात् पूर्वं सर्वे शिक्षकाः एकवारं यदा मेलितव्यः तर्हि वरं भवति। आम्, मिलामः। पूर्वं दिनाङ्कान् अपि अस्माभिः चिन्तिताः खलु? तत्र विकल्पद्वयम् आसीत्, यथा 15तमः आगस्ट् वा 1 सेप्टेम्बर् इति विकल्पद्वयम् आसीत्। एवं वा? सेप्टेम्बर् 15 अथवा सेप्टेम्बर् मासान्ते वा इति मम मनसि अस्ति, न जानामि, पश्यामः। तत्र केचन मित्राणि इदानीं वेब्सैट्, आर्षसेवाकेन्द्रं वेब्सैट् इति निर्माणं कुर्वन्तः सन्ति, अतः तदपि ते किम् उक्तवन्तः, तस्य निर्माणं अपि आवश्यकम् इति उक्तवन्तः। प्रायः आरम्भं कर्तुं शक्नुमः। कांचन कक्षाः महोदय सम्भाषणार्थं योजनीयाः, अतः यदा किञ्चित् शीघ्रम् आरम्भं कुर्मः चेत् सुलभं भवति। अस्तु, कुर्मः। तर्हि सम्भाषणस्य अभ्यासः, यदा लता कक्षा अस्ति तर्हि प्रवेशस्य अभ्यासः, यदा इति मम चिन्तनमस्ति, यदा वयं सर्वे मिलित्वा कोऽपि निर्णयं कुर्मः चेत् तस्य अनुपालनं कुर्मः। आं भोः, करिष्यामः। हैवर् महोदय, सः इदानीं शिक्षा इति 3. स्तरं पाठयति। वदतु भोः, कथम् अस्ति भवतः अनुभवः? कालिफोर्निया राज्ये कार्यं कुर्वन् अस्ति हैवर् महोदयः। भवान् सूत्रधारी रूपेण सम्यक् कृतवान् शुक्रवासरे, सम्यक् आसीत्। तत्र वदतु भवान्, इदानीं वदतु, अनन्तरम् अहं धन्यवादः। इदानीं सन्दीपमहोदयस्य वचनं श्रुत्वा अहमपि प्रेरितः भवामि। कक्षा शीघ्रमेव आरब्धा भवेत् इति सर्वम्। अहम् एकमेव वक्तुम् इच्छामि। सर्वे बहवः अत्र वदन्ति यत् सम्भाषणस्य कौशलं कथं वर्धनीयम् इति, तेषां मनसि विचारः अथवा समस्या अस्ति, कथं वर्धनीयम् इति। अहं तु वर्षद्वयात् पूर्वमेव संस्कृतसम्भाषणस्य पठनम् आरब्धवान्। ततः पूर्वं किञ्चित् संस्कृतं ज्ञातवान्, परन्तु सम्भाषणस्य विषये किमपि न ज्ञातवान्, किमपि न कृतवान् अपि। वर्षद्वयात् पूर्वं संस्कृतभारत्याः परिचयम् अहं प्राप्तवान्। ततः परमेव संस्कृतसम्भाषणं कर्तुम् आरब्धवान्। ततः पूर्वं संस्कृते सम्भाषणं कर्तुं शक्नुमः इत्यपि अहं न ज्ञातवान्। संस्कृतं सम्भाषण भाषा अस्ति इत्यपि न ज्ञातवान्। अहं चिन्तितवान् केवलं संस्कृतं पुस्तके एव अस्ति, तत्र पठनीयमेव, किमपि वदनीयं मास्तु इत्येव अहं चिन्तितवान्। परन्तु
गच्छता कालेन अहम् उपायद्वयं ज्ञातवान्, 2 strategies कौशलस्य वर्धनाय उपायद्वयं। प्रथमम् अस्ति श्रवणं, प्रतिदिनं संस्कृतस्य श्रवणं। वयं किमपि न वदामः चेदपि श्रवणेन श्रुत्वा नूतनाः शब्दाः आगच्छन्ति अस्माकं मनसि, अस्माकं मस्तिष्के, in our brains मार्गाः उत्पन्नाः भवन्ति। there will patterns will be formed, new connections will be formed। तेन अस्माकं सम्भाषणाय अपि भाषणाय अपि लाभाय भवति। it helps with even the speaking, even if you just listen। सः एकः उपायः। द्वितीयः उपायः अस्ति भाषणं। अत्र समस्या अथवा संशयः अस्ति, अहमेव संस्कृतं वदामि, मम परिसरे कोऽपि संस्कृतवाचिनः न सन्ति, केन सह अहं सम्भाषणं करोमि इति प्रश्नः उदेति, निश्चयेन उदेति एषः प्रश्नः। तस्य उत्तरम् अस्ति, सर्वदा एकः अस्ति येन वयं सम्भाषणं कर्तुं शक्नुमः। सः कः इत्युक्ते आत्मानं। अस्माभिः सह एव वयं सम्भाषणं कर्तुं शक्नुमः। सुलभः एषः उपायः। किं कुर्मः इत्युक्ते, यदा वयं अन्येन सह अन्यया भाषया वदामः, इदानीम् अहं मम गृहे यदा अहम् आङ्ग्लभाषा अथवा तमिळ्भाषा इति उपयुज्य वदामि, तर्हि मम मनसि किं भवति, संस्कृतेन एतत् वाक्यं कथं वदामि इति अहं चिन्तयामि। चिन्तयित्वा संस्कृतेन अपि अहं तत् वदामि। अन्ये जनाः न अवगच्छन्ति चेत् चिन्ता नास्ति, परन्तु वयं तथा संस्कृतस्य उपयोगं आत्मना सह एव सम्भाषणं कर्तुम् अग्रे गच्छामः। तर्हि शीघ्रं झटिति संस्कृत भाषणकौशलं वर्धते एव इति कापि चिन्ता नास्ति। अतः अस्तु, भवन्तः सर्वे बहु उत्सुकाः सन्ति, अतः प्रतिदिनं किमपि शृण्वन्तु इति उत्तमः उपायः। इदानीं आन्लैन् यूट्यूब् मध्ये बहूनि चलच्चित्राणि सन्ति, परन्तु किं श्रोतव्यं तत्रापि अस्ति, तत्रापि किमपि अस्माभिः चिन्तनीयम्। एनी संस्कृतं वीडियो इफ् वी वाच्, तत्र तावान् उपयोगः नास्ति, तावत् प्रयोजनं नास्ति। किमर्थम् इत्युक्ते, अस्माकं स्तरे प्रस्तुतः युक्तं चित्रं दर्शनीयं। We have to see the video that corresponds to our level of संस्कृतं। तत्र किं वदामि, राष्ट्रीय संस्कृत संस्थानम् इति अस्ति, RSS। ते एकाम् आवलिं रचितवन्तः। तत्र 20,100 चित्राणि सन्ति, 120 वीडियोस् सन्ति। आन्लैन् प्राप्तुं शक्नुमः। तत्र गत्वा प्रत्येकं दिनम् अथवा पर्यायदिने वयम् एकं चित्रं शृणुमः, केवलं शृणुमः चेदपि सम्भाषणं कर्तुं निश्चयेन शक्नुमः इति मम अनुभवः अस्ति। अस्तु, तदेव वक्तुम् इष्टवान्। अग्रे यथा जयकुमार महोदयः वदति, मालती इति तृतीयस्तरीयकक्षा भवति, तत्र अहं चालयामि। अहमपि तस्मिन् स्तरे पूर्वं न पठितवान्। इदानीं
चलचित्राणि दृष्ट्वा एव कक्षां चालयामि परन्तु भवन्तः भवताम् उत्सुकं दृष्ट्वा अहमपि प्रेरितः अभवम् तत्र स्नातकोत्सवे अपि बहु उत्तमानि चित्राणि रूपकाणि इति सर्वम् अभवन् अतः छात्राणां सम्बन्धेन अहं बहु ज्ञानं अपि च स्नेहं प्राप्नोमि अतः बहु धन्यवादाः सर्वेभ्यो आम् श्रवणेन महोदय मालती कक्षा कदा भविष्यति कस्मिन् वासरे इदानीं भवान् शीघ्रमेव आरम्भं कर्तुम् इच्छति अतः अहमपि प्रेरितः भवामि प्रायः सेप्टेम्बर् मासस्य मध्ये इति तस्मिन् समये वासरे इत्युक्ते प्रायः शुक्रवासरे अपि भवितुम् अर्हति शुक्रवासरे मालती भवति शुक्रवासरे I just have one question. Can't anyone attend Malati before doing Lata, or both of them can't it be done together? तत्र न कर्तव्यम् इति किमपि नियमः नास्ति तत्र यथा हैवद् महोदय उक्तवान् यत्किमपि श्रवणेन अस्माकं संस्कृत ज्ञानं वर्धते इति न किमपि नियमः नास्ति तत्र तत्र अस्माकं स्तरस्य अनुकूलं भवितुमर्हति अतः केचन वदन्ति सस्यं कष्टः आसीत् इति लता अपि कष्टम् आसीत् इति अतः यदि सस्यं कष्टम् आसीत् लता अपि कष्टम् आसीत् इत्युक्ते लता प्लस् मालती कथं भविष्यति इति भवानेव चिन्तयतु गृहकार्यं भविष्यति अतः प्रायः चिन्तयतु भवान् यदि भवान् योजयितुम् इच्छति चेत् निश्चयेन योजयतु किमपि अहं न कर्तुं शक्नोति इति अहं न वदामि योजयतु भवान् अपि उत्सुकः अस्ति अतः भवान् ज्ञात्वा एव भवान् पृष्टवान् अतः निश्चयेन भवान् योजयतु अनिल महोदय सम्यक् उत्तमः प्रश्नः धन्यवादः ततः पूर्वम् अनिल महोदयः लता कक्षायाः वीडियोस् अपि द्रष्टुं शक्नोति इदानीं वीडियोस् अस्ति प्लेलिस्ट् अस्ति हर्ष यूट्यूब् चैनल मध्ये सेप्टेम्बर् मासपूर्वं अनिल महोदयः वीडियों द्रष्टुं शक्नोति प्रायः तत्र यथा हैवद् महोदय उक्तवान् श्रवणं कर्तुं अहं पूर्वं किं मम प्रायः वार्ता मह्यं रोचते वार्ता नरेन्द्रमोदी महोदय किं कृतवान् अद्य तमिळ्नाडुराज्ये किम् अभवत् अमेरिकादेशे ट्रम्प् महोदयस्य किमपि हास्यगणिकाः सन्ति वा न वा इत्यादि विषयानि अहं श्रोतुम् इच्छामि सर्वदा अतः दूरदर्शनकेन्द्रस्य प्रायः 10 निमिषानि यावत् वार्ता अस्ति तद् वार्तां श्रोतुम् इच्छामि एवमेव यद् विषयं भवान् इच्छति तस्मिन् विषये किमपि श्रोतुम् अवकाशः अस्ति वा इति प्रायः लक्ष्मण महोदय हैवद् महोदय एवं ते जानन्ति लक्ष्मण महोदय अपि सर्वदा किमपि लिङ्क् प्रेषयति खलु किमपि लिङ्क् अहं किमपि द्रष्टुं समयः नास्ति एव तदेव मम क्लेशः किन्तु तम् इदानीं पृच्छामः किमपि सस्यं स्तराणां छात्रेभ्यः किमपि श्रोतुम् एतत् शृण्वन्तु प्रथमः स्तरः एतत् द्वितीयः स्तरः इति किमपि यदि स्थापयामः चेत् अस्माकं गूगल ड्रैव् मध्ये अनेके जालपुटानि लिङ्क्स् सन्ति तत्र किन्तु तत्र मम अनुकूलं किमपि अस्ति वा इति मम स्तरस्य अनुकूलम् इति प्रश्नः अस्ति अतः प्रायः किमपि साहाय्यं
कर्तुं शक्नोति वा लक्ष्मण महोदय? आम् आम् निश्चयेन निश्चयेन अहं हैवत् महोदयः वदति राष्ट्रीयसंस्कृतसंस्थान् अथवा इदानीं नेम् चेञ्ज् कुर्मः लैक् सेण्ट्रल् संस्कृत यूनिवर्सिटी इति चैनल यूट्यूब चैनल अस्ति राष्ट्रीयसंस्कृतसंस्थान् चैनल चेञ्ज् अभवत् आकाशवाणी अपि अस्ति रेडियो इति अपि अहं श्रुतवान् किञ्चित् कालं पूर्वम् अहं लिङ्क्स् कलेक्ट् कृतवान् अहं गूगल ड्रैव् मध्ये स्थापयामि अहम् अन्यं कार्यमपि पूर्वं न कृतवान् परन्तु राष्ट्रीयसंस्कृतसंस्थान् अथवा सेण्ट्रल् संस्कृत यूनिवर्सिटी यूट्यूब चैनल मध्ये 20 वीडियोस् अस्ति परन्तु वीडियोस् विवरणं नास्ति लेक्चर 1 लेक्चर 2 लेक्चर 120 लेक्चर 1 तः लेक्चर 120 पर्यन्तम् इति लिखितवन्तः विवरणं नास्ति अहं विवरणं मम मह्यं लैक् लिखितवान् पूर्वं न लिखितवान् परन्तु टापिक् वैस् लिखितवान् विभक्ति विषये अहं कंप्लीट कृतवान् प्लेलिस्ट् अपि कृतवान् इदानीम् अहं किं कृतवान् अहम् एकं फेस्बुक पेज् यूट्यूब चैनल च फॉर्म स्टार्ट् आरम्भं कृतवान् लघु लघु टॉपिक्स अहं प्रेषयामि लैक् प्रायः विभक्ति तृतीया विभक्ति पार्ट 1 चतुर्थी विभक्ति पार्ट 2 अथवा विधिलिङ्ग् लकार पार्ट 1 पार्ट 2 इति लघु लघु वीडियोस् अहं प्रेषितवान् पुनः पुनः वयं श्रुत्वा माइंड रजिस्टर आगमिष्यन्ति अपि च अहं प्रतिदिनं किं करोमि स्नानं करोमि स्नानं कुर्वन् वीडियोस् शृणोमि संस्कृतसंस्थान् अथवा अन्याः वीडियोस् स्नानं कुर्वन् शृणोमि यदा अहं स्नानं करोमि तदा अहं प्रतिदिनं शृणोमि बहु उपयोगम् अस्ति तदपि सम्यक् सम्यक् सुधर्मा इति अहं तस् वार्तापत्रिका अपि अस्ति तामपि अहं मह्यं बहु रोचते किमित्युक्ते तत्रापि वार्ता अनेकेषु प्रदेशेषु किं किं प्रचलन्ति इति ते लघु वार्तापत्रिका अस्ति प्रायः वयं सर्वे पठितुं न शक्नुवन्ति सर्वं पूर्णम् अतः तत्र ये यत्किमपि भवन्तः इच्छन्ति यथा राम अयोध्यानगरे राममन्दिरं तत्र मन्दिरे भूमिपूजा अभवत् इति तत्र वयं विषयं तु जानीमः अतः यद् विषयम् अस्माभिः ज्ञातं तस्मिन् विषयं प्रति यदि वयं वार्तां पठामः तर्हि अवगमनं सुलभेन भवति तथापि कथामपि पंचतन्त्रकथा वा रामायणं वा इत्यादि कथां वयं जानीमः अतः तत्र अपि किमपि यदि वीडियोस् वा ऑडियोस् सन्ति चेत् सम्यक् भविष्यति सम्यक् इदानीं तु समयः इदानीं 11:00 अभवत् अन्यः किमपि प्रश्नाः सन्ति वा प्रश्नाः विचाराः many of my friends wants to join the class. How do they join? Would you be sending us the registration time, or should they send you an email? मास्तु पूर्वं यथा अभवत् तथैव प्रायः registration form इत्यादि भवति तस्मिन् तेन प्रकारेण कर्तुं शक्नुमः अत्र प्रेषयामः वाट्साप् द्वारा विषयान् प्रेषयामः चिन्ता मास्तु लावण्या भवती अपि अग्रिमस्तरं गन्तुम् इच्छति वा
Lata Kaksham. Sorry, I didn't understand. अग्रिमस्तरं लता कक्षां गन्तुम् इच्छति वा? Yes, sure. उत्तमम् उत्तमम्. अन्ये विचाराः, प्रश्नाः? सर्वं शुभं भवतु इति अस्माकं प्रार्थना अस्ति. अनन्तरं प्रायः ये कोऽपि साहाय्यं दातुम् इच्छन्ति, इत्युक्ते इदानीं ये लता सत्सं कक्षां समाप्तं कृतवन्तः, ते यदि गृहकार्यपत्राणि संशोधनं कर्तुं साहाय्यं कुर्वन्ति चेत् सम्यक् भवति. शिक्षकानां समयः किञ्चित् सुलभं भवति तत्र. सो तत्र ये कक्षा समाप्तं कृतवन्तः ते सस्यं वा लता वा इत्यादि. अतः अहमपि प्रेषयामि, ईमेल् इत्यादि प्रेषयामि. सो तत्र यथा पूर्वम् अभवत्, सो सर्वे मिलित्वा प्रायः 10 जनाः मिलित्वा संशोधनं कुर्मः चेत् अस्माकं भारं लघु भवति. अतः चिन्तयन्तु. Who are the people who used to check our assignments? अस्ति खलु लक्ष्मण महोदयः. तत्र भवान् सः असति. तत्र वदतु लक्ष्मण महोदय, कथां वदतु. के इति. अहं किञ्चित् प्रायः 10 गृहपाठान् कृतवान्, शुद्धीकरणं कृतवान्. अहं चिन्तयामि भानुमहोदयः कृतवान् अनेकाः गृहपाठान् शुद्धीकरणं कृतवान्. गङ्गोत्री महोदया अपि सम्यक् अनुभवम् अस्ति. अहमपि यदा अहं शुद्धीकरणं कृतवान् तदा रेफरेन्स् ज्ञानं प्राप्तवान्. प्रतिवारं रेफरेन्स् करणीयम्. किं उत्तरं सम्यक् वा असम्यक् वा इति किमर्थं रेफरेन्स् करणीयं. तस्मात् अहमपि ज्ञानं प्राप्तवान्. सो बहु सम्यक् अनुभवम् आसीत्. सम्यक्. भानुमहोदय, हैवर्द्, लक्ष्मण, अनन्तरं मीनाक्षी, अनन्तरं सङ्गमित्रा इदानीं नास्ति. सङ्गमित्रमहोदयः अस्ति वा? तस्याः पुत्र्याः विवाहम् अभवत्. अनन्तरं तस्याः कार्यमपि नूतनं कार्यं प्राप्तवती सा. अनन्तरं प्रायः कार्ये मग्ना अस्ति सा. अपि So are they basically our Lata seniors, right? Mostly. आम्. ते लता कक्षायाम् आसन् ते. Now you can take that place, Anil Mahodaya. तेषां स्थाने भवान् तिष्ठतु. अनिल महोदय अपि बहु उत्साहेन प्रश्नं पृष्टवान्. यदि 1 मार्क् वयं सब्ट्राक्ट् कर्तुं चेत् कुर्मः चेत् अनिल महोदय किमर्थं 1 मार्क् भानु महोदय अथवा मीनाक्षी महोदयः डिटेल्ड आन्सर्स् प्रेषितवन्तः. धन्यवादः. एकवारम् अहं मैनस् कृतवान्. अनिल महोदय प्रेषितवान् किमर्थम् इति. अहं न उत्तरं दत्तवान्, परन्तु भानु महोदय डिटेल्ड् उत्तरं दत्तवान् किमर्थम् इति. वयं सर्वे धार्मिकाः स्मः. अतः किमपि राण्डम् किमपि न
कुर्मः वयम् आम् No, not because of that. I wanted to understand what my mistake is so that I can fix that. That is my intention. आम् आम् सत्यमेव सत्यं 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 अस्तु सम्यक् सर्वे सावधानेन जीवनं यापयन्तु किञ्चित् कोरोना विषाणुना वयं सर्वे किञ्चित् गृहे एव बन्धाः भवामः अतः सावधानमेव प्रायः अस्माकं जीवने इदानीं सावधानेन यापयामः अत्र कक्षा तु अस्मान् it keeps us busy these classes keeps us away from this TV Republic TV इत्यादि and इदानीं कोरोना विषयं प्रति किञ्चित् वार्तां तु किञ्चित् न्यूना अभवत् पूर्वं तु सर्वदा कोरोना एव कोरोना कुत्र सर्वे कोरोना विषाणु प्रति एव के किं कुर्वन्ति इति इदानीम् औषधम् इति सर्वत्र तस्मिन् विषये किञ्चित् चर्चां भवति प्रायः वयमपि प्रार्थयामः शीघ्रं किमपि आयुर्वेदस्य औषधं वा अथवा आधुनिक औषधं वा किमपि इति अस्माकं प्रार्थना अस्ति एव अतः सर्वे सावधानेन जीवन्तु तिष्ठन्तु अस्तु समापयामः वा महोदय एकः प्रश्नः वदतु आगामी संवत्सरे भवान् किमपि पाठयिष्यति वा अहं इदानीं ब्रह्मसूत्रशङ्करभाष्यम् इति एकं पाठं स्वीकृतवान् प्रति शनिवासरे तत्र अनन्तरं कठोपनिषद् अथवा तथा शङ्करभाष्यम् अनन्तरं भगवद्गीता शङ्करभाष्यम् एतान् पाठान् स्वीकृतवान् पठामि अहं किन्तु तत्र अस्माकं स्वामिनः सन्ति अत्र सः उक्तवान् पाठयतु इति तं मां पाठयतु इति न उक्तवान् यथा पाठयतु इव अतः अहं सर्वं पाठान् पठित्वा तत्र कक्ष्यायाम् अहं वदामि तत्र भाष्यस्य तात्पर्यं किम् इति अनन्तरं सः वदति स्वामिनः पूर्वं स्वामी दयानन्दस्वामिनः एवम् उक्तवन्तः स्वामी सिद्धबोधानन्द एवम् उक्तवन्तः इति सः अपि वदति अतः वर्गत्रयं तत्र अस्ति अहमपि एकं वेदान्तवर्गं चालयामि वा इति मनसि विचारः अस्ति प्रकरणग्रन्थः वा उपनिषदः वा इति इदानीं निश्चितं न कृतं मया अहं सन्देशं ददामि यदा अहं निश्चयं कृत्वा किमपि इच्छति वा भवान् भानुमहोदय आं महोदय ते संस्कृतभाषायां भविष्यन्ति वा आङ्ग्लभाषायां वा संस्कृतभाषायां तु प्रायः इदानीं वेदान्तकक्षां अहं कर्तुं शक्नोमि वा इति न जानामि अहं प्रायः न शक्नोमि आङ्ग्लभाषायामेव सरलं भवति किम् इत्युक्ते तत्र सूक्ष्मविषयाः अपि सन्ति ये विषयाः संस्कृतभाषया करणीयं तत् संस्कृतभाषया एव करोमि किन्तु आङ्ग्लमाध्यमे एव इदानीं प्रायः करोमि चिन्तयामि अन्यः एकः विषयः अपि आसीत् तत्र अनन्तकल्याणकृष्णन् महोदय माम् आहूतवान् ह्यः आहूय सर्वे जानन्ति खलु सः अतिथिः आसीत् सः आहूय सः उक्तवान् भोः कार्यक्रमं बहु सम्यक् आसीत् किमित्युक्ते आन्लैन् माध्यमे ते अपि कार्यं कुर्वन्ति प्रायः वयमेव प्रथमं कार्यं कृत्वा तस्य सहायम् इत्यादि प्राप्तवन्तः
सम्यक् आसीत्, सर्वे सर्वे संस्कृतं सम्यक् वदन्ति, तेषाम् उच्चारणं स्पष्टम् अस्ति इति सः उक्तवान्। सः आश्चर्यम् अनुभूतवान्। सः वीडियो रेकार्डिङ्ग् अपि किञ्चित् प्रेषयतु इति अपि उक्तवान्। सः पश्यतु, सः अध्यक्षः अस्ति, तमिळ्नाडु राज्य केन्द्रस्य संस्कृतभारत्याः अध्यक्षः अस्ति। सः एवम् उक्तवान्। अहमपि तम् उक्तवान्, प्रश्नपत्रं प्रति सर्वे उक्तवन्तः किल, प्रश्नपत्रं किञ्चित् सरलम् आसीत् इति, डिड् नाट् चैलेंजेस् इति अहम् उक्तवान्। सः इदानीं चिन्तयति, यदि यदि प्राचीन प्रश्नपत्रम् आसीत्, पास्ट् क्वेश्चन् पेपर्स्, तमिळ्नाडु राज्यस्य मास्तु चेत् प्रायः कर्णाटकराज्यस्य वा किमपि प्राचीन प्रश्नपत्रं यत् सरलं नास्ति, अ इति लिखतु इत्यादि प्रश्नान् तु उचितं नास्ति। अतः सः बहु आनन्दम् अनुभूतवान् उत्सवं प्रति। आम्, सः माम् आहूतवान् एव। आन्लैन् माध्यमे एवं कृतवन्तः इति तस्य बहु आश्चर्यः। आन्लैन् माध्यमे वस्तुतः यदि बहिः ट्रेडिशनल् मेथड्स् आफ् मीटिङ्ग्, प्रायः प्रकोष्ठे भवने मिलित्वा शिबिरं वा उत्सवं वा वयं सर्वे गतवन्तः, अस्माकम् अनुभवः अस्ति, किन्तु आन्लैन् माध्यमे एवं कृतम् इति प्रायः तस्य आश्चर्यः। अतः तत् श्रुत्वा अहमपि सन्तोषम् अनुभूतवान्, महान् सन्तोषः। अन्यः किमपि प्रश्नाः सन्ति वा, विचाराः? सम्यक्, तर्हि अनन्तरं पुनः मिलामः, प्रायः मासे मिलामः। सन्दीप महोदयस्य, हयवर्ध महोदयस्य तथा हरिप्रिया भगिन्याः विचारान् श्रुतवन्तः वयं। सो वयं प्रायः सन्देशमपि दद्मः वाट्साप् द्वारा, ईमेल् द्वारा। धन्यवादः सर्वेभ्यः, अस्माकं हार्दिक शुभाशयाः। पुनर्मिलामः एकवारं। पुनर्मिलामः। धन्यवादः सर्वे। मन्त्रम् उक्त्वा एकवारं मन्त्रम् उक्त्वा ओम नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम। धन्यवादः। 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 शुभरात्रि। धन्यवादाः। शुभरात्रि। Maji, you may be missing Mohini, so on behalf of her, I'll ask, will Haivat Mahodaya give the same level of homeworks like you do in our Shiksha class? तत्र विचाराः सन्ति, बहवः विचाराः सन्ति, पश्यामः कथं भवति इति। वयं निश्चितवन्तः तत्र गृहकार्यम् अधिकं कष्टं न दद्मः इति वयं तस्मिन् विषयं प्रति चर्चां कृतवन्तः। अतः प्रायः किञ्चित् सुलभः एव भवति। Do we have class until the new class starts, or that's it? We don't have classes. It's a break now. हरिप्रिया भगिनीं पृच्छामः, सस्यं कक्षा समाप्ता वा इति तां पृच्छामः। प्रायः लता कक्षायां प्रायः मिलामः वा इति चिन्तयामः। प्रश्नपत्रम् अस्ति, प्रश्नपत्रस्य चर्चां कर्तुं शक्नुमः खलु? इच्छन्ति वा? We did that in our class, Sasyam class. लता कक्षायाम् अभवत् वा? न अभवत्। अस्तु, चिन्तयामः।
अस्तु धन्यवादः हरि ओम् नमो नमः धन्यवादः नमो नमः सर्वेभ्यः धन्यवादः धन्यवादः